முகிலச்சர்ல வேணுகோபாலேயே ஸ்வீன் ஓம் ஷாம் ஓம் ஜம் ஐம் ஓம் ராம் லோம் ஃப்ரம் ஓம் நம சிவாயேணுதாய நம ஐம் திரௌபிரம் ஸ்ரீம்ணுதலட்சீதேவ நம ஓம் ஹ்ரீம் விஷ்ணுத்தையே கமலாலிமேணுச்சக்கமா நம ஓம்மா நம விஷ்ணே நம வராம ॐ श्री आदिवराह स्तोत्रम् भुजेरीकृतम् धरण्युवाच नमस्ते देवदेवेश वराघवदनाच्युत क्षीरसागर सङ्काश वज्रशृङ्गमहाभुज उद्धृतास्मि त्वया देव कल्पादौ सागर सागरम्बसः सहस्रबाहुना विष्णो धारयामि जगन्त्यहम् अनेकदिव्याभरणयज्ञसूत्रविराजित अरुणारुणाम्बरधरा दिव्यरत्नविभूषित उद्यद्भानुप्रतीका च पादपद्मनमो नमः बालचन्द्राफलं स्त्राग्रा महाबल पराक्रम दिव्यचन्दनलिप्ताङ्गतप्त काञ्चनकुण्डल इन्द्रनीलमणिज्योतिहेवाङ्गदविभूषित वज्रदंस्राग्रनिर्भिन्ना हिरण्या च महाबल पुण्डरीकाभि पुण्डरीकाभिताम्राक्षसामस्वनमनोहर मृतिसीबन्दभूषात्मम् सर्वात्मम् चारु विक्रमचतुरान शिम्भुभ्याम् वन्दिता यतलोचना सर्वविद्यामयाकारा शब्दातीत नमोन्नमःन्द विग्रहानन्दकाल नमो नमः इति श्री श्रीस्कन्दपुराणी वेङ्कटाचलमहात्म्ये श्रीभूदेवीकृता श्रियादिवराहस्तोत्रम् सम्पूर्णम् श्रीवराहस्तोत्रम् श्री यज्ञवराहमूर्तिस्तुति भागवती कृषय ऊचुः जितम् जितम् ते जितयज्ञभावनात्रयीम् तनूम् स्वाम् परुधुम् वते नमः शद्रोमगत्ते सुनिलिल्युरध्वरास्तस्मै नमः कारणसो करायते रूपम् तवै तन्ननु दुष्कृतात्मनाम् दुर्दर्शनम् देवयदध्वरात्मकम् छन्दांसि यस्य त्वति बर्हिरोम स्वाज्यम् दृशि त्वम् गृषु चातुर्होत्रम् चमसा कर्णरन्ध्रे प्रासृत् प्राचित्रमास्ये ग्रसने ग्रहाः सु ते यच्छर्वणम् ते भवनग्निहोत्रम् भगव, दीक्षानु दीक्षानुजन्मोपसदशिरोधरम् त्वम् प्रायणीयोदयनीयदंष्टः जिह्वा प्रवर्गस् तव शीर्षकम् क्रतोः सवोहिते चितयोऽसवोहिते सोमस्तुरेतः सवनान्यवस्थितिः संस्ताविभेदास्तवदेव धातवः तत्राणि सर्वाणि शरीरसन्धिस्त्वम् सर्वयज्ञक्रतुरिष्टिबन्धनः नमो नमस्ते मन्त्र देवता द्रव्याय सर्वक्रतवेक्रियात्मने वैराज्यभत्तात्मजयानुभावित ज्ञानाय विद्यागुरवे नमो नमः नंसाग्रकोट्या भगवंस्पयाधृत विराजते भूधर भू स भूदर यथावन्वनान्नेः धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी त्रयीमयम् रूपमिदम् च सौकरम् भूमण्डलेनाददता दृतेन ते चकासि शृङ्गोढगेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयैनाम् जगताम् सुतसतस्तुषाम् लोकाय पत्नी पत्नीम पत्नीमचिता पत्नीमसितमातरम् पिता विधेम चास्यै नमसा सख त्वया यस्याम् स्वतेजोऽग्निवारणावधा प्रभो प्रभोरसम् गताया भुव बुद्धिबर्हणम् न विस्मयोऽसौ त्वये विष्व विस्मये होमायगेयेदम् ससृजेति विस्मयम् विदुन्वत वेदमयम् निजम् वपोजनस्तपः स्तपः सच्च निवासिनो वयम् सतासिको शिवाम्बुबिन्दुभिर्विमृज्यमाना वृशमीज पाविताः स वैव भ्रष्टमतिस्तवैशते यः कर्मणम् पारमपारकर्मणः यद्योग मायागुणयोगमोहितम् विश्वम् समस्तम् भगवन् विदेहिशम् इति श्रीमद्भागवते महापुराणे तृतीयस्कन्दे त्रयोदशोऽध्याये श्रीयज्ञवारागमूर्तिस्तुतिः भूवारागस्तुतिः सम्पूर्णम् ो वाराहि स्तुतिः वाराहस्तुतिः ब्रह्मादिक्रोतम् ब्रह्मोदय उवातुः जय देवमहापौत्रिम् जयभूविधराच्युता हिरण्या च महारक्षो विदारणविचक्षणाम् त्वमनादिरनन्तश्च तत्त्वस्तपत्तः परतरो न हि त्वमेव सृष्टिकालेऽपि विधिर्भूत्वा चतुर्मुखः रुजस्ये जगत् सर्वम् पाशि विष्णुम् समन्ततः विश्वम् कालाग्निरुद्ररूपी च कल्पाम् ते अन्तर्यामी भवान् देव सर्वकर्ता त्वमेव हि निःपृष्ठम् ब्रह्मणो रूपम् न जानन्ति सुरास्तव प्रसीदभगवन् विष्णो भूमिम् स्थापय पूर्ववत् सर्वप्राणिनिवासार्दवत्सुवन् बुधव्रजाः इति तीवरा वराहपुराणे वेङ्कटाचलमाहात्म्य देवकृत श्रीवराहस्पुतिः सम्पूर्णम् ओ श्रीवराहस्तुति पद्मपुराणे सेवावतुः नमो यज्ञवराहाय नमस्ते शतबाहवे दे। नमस्ते देवदेवाय नमस्ते विश्वरूपिणे नमस्तिस्वरूपाया सर्वयज्ञस्वरूपिणि कलाकाष्टानिमेषाय नमस्ते कालरूपिणि भूतात्मने नमस्तुभ्यम् ऋग्वेद वपुषे तथा सुरात्मने नमस्तुभ्यम् सामवेदाय ते नमः ओङ्काराय नमस्तुभ्यम् यजुर्वेदस्वरूपिणे रुचस्वरूपिणे चैवाचतुर्वेदमयाय च नमस्ते वेदवेदाङ्गासाङ्गोपाङ्गाय ते नमः गोविन्दाय नमस्तोभ्यम् मनादिनिधनाय च नमस्ते वेदविदुषे विशिष्टैकस्वरूपिणे श्रीभूलीलाधिपतये जगत्पित्रे नमो नमः इति श्रीपद्मपुराणे उत्तरखण्डे सप्तत्रिंशदधिकद्विशततमोऽध्याये देवकृत श्रीवराहस्तुतिः सम्पूर्णम् ॐ श्रीवराहदेवतायै नमः ॐ श्रीवराहदेवतायै नमः श्रीवराघदेवतायै नमः वराघस्तोत्रजतनामस्तोत्रम् अज करिष्ये न ध्यानम् श्वेतम् सुदर्शनधराधराङ्कितबाहुयुग्मम् दंसाकरालवदनम् धरया समेतम् ब्रह्मादिभिः स्वरगणैपरिसेव्यमानम् ध्यायेद्वराहवपुषम् निगमैकवेर्यम् स्तोत्रम् हीवराभोमहीनादः पूर्णानन्दो जगत्पतिः निर्गुणो निष्कलोऽनन्तो दण्डकान्तकण्डकान्तकृद्दव्ययः हिरण्याक्षान्तकृद्देव पूर्णाड्गुण्यविग्रहः विहारी च सर्वप्राणिहिते रतः अनन्तरूपोऽनन्तश्रीर्जितमन्योर्वयापहः वेदान्तवेद्यो वेदी च वेदगर्भः सनातनः सहस्राक्षपुण्यगन्धः कल्पकृषितिवृद्धरिः पद्मनाभःसुराध्यक्षो हे बाङ्गो दक्षिणामुखः महाकोलो महाबाहुः महादेवम् नमस्कृतः ऋषी केशप्रसन्नात्मा सर्वभक्तवयापहः यज्ञवृत्तकृतयज्ञकृत्थाक्षीयज्ञाङ्गो यज्ञवाघनः हव्य अव्यदेवश्च सदाव्यक्तसदाव्यक्तः कृपाकरः देवभूवि गुरुः कान्तो धर्मपुष्यो वृषाकपिः का सवत्तुण्डोऽवक्रदम् सोऽनीलकेशो सो महाबलः भूतात्मा वेदनेता च वेदहतृशिरोहरः वेदान्तविद्वेदमुख्यः सर्ववेदप्रवर्तकः गभीराष्टस्थिधा श्रिधामा च गभीरात्मा मरेश्वरः आनन्दवनगो दिव्यो ब्रह्मना सा समुद्भवः सिन्धुतेरनिवासी च क्षेवमकृत्साम् सात्त्व क्षेमकृत्सात्वताम् पतिः इन्द्रत्तन्द्रत्राता जगत्रातान्द्रदोर्दण्डगर्वः सदोद्युक्तो निजानन्दो रमापतिः कृते प्रियः सुभङ्गश्चापुण्यश्रवणकीर्तनः सत्यकृत्सत्यगणसङ्कल्पः सत्यवाक्सत्यविक्रमः सत्ये निगूढः सच्यात्मा कलातीतो गुणादिकः परम् ज्योतिः परन्दामा परमाह् पुरुषः परः कल्याणकृत्कविः <SITUTION> <SITUTION> कर्ता कर्मसाक्षी जितेन्द्रियः कर्मकृत्कर्मकाण्डस्य सम्प्रदायप्रवर्तकः अर्वान्तकः सर्वगश्च सर्वदः सर्ववत्सकः सर्वलोकपतिः श्रीमान् श्रीमुष्णेशः सुवेक्षणः सर्वदेवप्रियः साक्षीत्येतन्नामाश्रकम् शतम् सर्ववेधादिकम् पुण्यम् वराहस्य महात्मरः तदतम् प्रातरुत्थाय हिता जितासरो जितक्रोधो जितक्रोधः पश्चान्मन्त्रमुदीरये ब्राह्मणो ब्रह्मविद्यायाम् च क्षत्रियो राज्यमाप्नुयात् वैष्योदन संवृद्धस्य सूत्रसुखमवाप्नुयात् स कामो लभते निष्कामो मोक्षमाप्नुयात् इति श्री श्रीवराहपुराणे धरणीवराहसंवादे सूश्रीभूवराहाष्टोत्तरस्तवः कम्पोर्णम् ॐ श्रीवराहस्वामिने नमः ॐ श्रीवराहदेविस्वामिने नमः मूगृहसिद्धिमन्त्रम् भूवराह मन्त्रम् ओम् नमो भगवते वाराहरूपाय वरा वाराहरूपाय भूर्भुवः स्मः शाम्पते भूपतित्वम् देहि देहि दापय स्वाहा ओम् भोवराहाय धरणे उद्धारकाय ओम नमः ओम् नमः श्रीवराहाय धरण्युद्धारणाय स्वाहा ॐ नमो भगवते वाराहरूपाय भोर्भुवःस्वः श्याम्पते भूपतित्वम् देहि देहि दापय स्वाहा ॐ भूवराहाय धरणि उद्धारकाय नमः ॐ नमः श्रीवराहाय धरण्युद्धरणाय स्वाहा ॐ नमो भगवते वाराहरूपाय भोर्भुवस्वः श्याम्पते भूपतित्वम् देहि देहि दापय स्वाहा ॐ भूवराहाय रणी उद्धारकाय नमः ओम् नमः श्रीवराहाय धरण्युद्धरणाय स्वाहा ॐ नमो भगवते वाराहरूपाय भोर्भवत्सवः शाम्पते भूपतित्वम् देहि देहि दापय स्वाहा ॐ भूवराहाय धरणी उद्धारकाय नमः ॐ नमः श्रीवराहाय धरण्युद्धरणाय स्वाहा ॐ नमो भगवते वाराहरूपाय भूर्भुवत्सुवः श्याम्पते भूपतित्वम् देहि देहि दापय स्वाहा ॐ भूवराहाय धरणे उद्धारकाय नमः ॐ नमः ॐ श्रीवराहाय धरण्युद्धरणाय स्वाहा ॐ नमो भगवते वाराहरूपाय भूर्भुवत्सवः शाम्पते भूपतित्वम् देहि देहि दापय स्वाहा ओम् भूवराय भूवराहाय धरणे उद्धारकाय नमः ओम् नमः वराहाय धरण्युद्धारणाय स्वाहा ओम् नमो भगवते वाराहरूपाय भूर्भुवः स्वाहा शम्पते भूपति त्वम् देहि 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 दापय स्वाहा ओम् भूवराहाय उद्धारकाय नमः ॐ नमः श्रीवराहाय धरण्युद्धरणाय स्वाहा ॐ नमो भगवते वाराहरूपाय भोर्भुव स्वाहा अम्पते भूपतित्वम् देहि देहि दापय स्वाहा ओम् भूवराहाय धरणि उद्धारकाय नमः ओम् नमः श्रीवराहाय धरण्युद्धरणाय स्वाहा ॐ नमो भगवते वाराहरूपाय भोर्भुव स्वाहा हम्पते भूपतित्वम् देहि देहि दापय स्वाहा ओम् भूवराहाय धरणीमुद्धारकाय नमः ओम् नमः श्रीवराहाय धरण्युद्धरणाय स्वाहा ॐ नमो भगवते वाराहरूपाय स्वाहा दम्पते भूपतित्वम् देहि देहि दापय स्वाहा ओम् भूवराहाय धरणीमुद्धारकाय नमः ओम् नमः श्रीवराहाय धरण्युद्धरणाय स्वाहा ॐ नमो भगवते वाराहरूपाय भोर्भुव स्वाहा कंपके भूपतिपय स्वाह ओं भू वराय धरनेकाय नम ओं नम श्रीवराय धरण्युरणा स्वाह ओं नमो भगवते वाराघ रूपयुवत्व कांपते भूति भूपति दापय स्वाह ओं भू वराय धरणे उधारकाय नम ओं नम श्रीवराय धरण्युद्धरणा स्वाह ओं नमो भगवते वाराहूर्भुवस्वाह शंपते देहि देहि दापय स्वाह ओं भूवराय धरण उधारकाय नम ओं नम श्रीवराय धरण्युरणा स्वाह ओं नमो भगवते देहि भूर्भुवस्व दापय स्वाहा ओं भूवराहाय

వింటూ ఉన్నట్టయితే ఆయురాలు గేషియరి కలుగుతుంది సకల సిద్ధులు కలుగుతాయి కలుగుతాయి భూ గృహ సిద్ధి తప్పకుండా కలుగుతుంది లభ్యం తథ్యం శుభం భూయా లోకా సమస్తోభవ